नतोऽस्मि। सर्वेभ्यः नमो नमः। अष्टांग योगस्य वयं ह्यः अङ्गानाम् उल्लेखं कृतवन्तः। अष्टांग योगः तत्र बहिरङ्गं यमः नियमः आसनं प्राणायामः प्रत्याहारः, अन्तरङ्गं धारणा ध्यानं समाधिश्च। एतेषां विषये चर्चा कृता। यमानां विषये चर्चा कृता। अहिंसा सत्य अस्तेय ब्रह्मचर्य परिग्रह यमः एते तु सार्वभौमा महाव्रतं। सर्वदा एतेषां पालनं करणीयमस्ति। योगमार्गे तदा एव प्रगतिः भवति। अनन्तरं नियमाः सन्ति। शौच संतोष तप स्वाध्याय ईश्वर प्रणिधानानि नियमाः। यदि एतेषां पालने काचित् बाधा भवति तर्हि प्रतिपक्ष भावनं करणीयमस्ति। अनन्तरम् एकैकस्य विषये तत्र चर्चा कृता अस्ति। कस्य पालनेन कीदृशं फलं भवति। अहिंसा सत्यम् अस्तेय ब्रह्मचर्यम् अपरिग्रहः एकैकस्य विषये तत्र फलम् उक्तमस्ति। किं भवति शौच संतोषः तपः स्वाध्याय ईश्वर प्रणिधानानि एवं एतेषां पालनेन कीदृशं फलं भवति इति उक्तमस्ति। आसन विषये स्थिरसुखम् आसनम् एवं तदा प्राणायामः। प्राणायामः चतुर्विधा उक्तः। बाह्यवृत्ति प्राणायामः, आभ्यन्तरवृत्ति प्राणायामः, स्तंभवृत्ति प्राणायामः, बाह्याभ्यन्तर विषयाक्षेपी प्राणायामः एवं देश काल संख्या विपरिदृष्टा सह दीर्घ भवति सूक्ष्म च भवति। एवं प्राणायामस्य विषये विस्तरेण वर्णनम्। ततः क्षीयते प्रकाशावरणं। प्राणायाम अभ्यासं वयं कुर्मः, प्रकाशावरणं क्षीयते तदा। अथ च मनसः धारणासु अपि योग्यता भवति। अनन्तरं प्रत्याहारः। स्वविषय असंप्रयोगे चित्तस्वरूपानुकार इव इन्द्रियाणाम् इति अस्ति प्रत्याहारः। चित्तस्वरूपस्य अनुकारः भवति इन्द्रियाणां। स्वविषयेषु यदा असंप्रयोगः भवति तस्य अवस्थायां प्रत्याहारः। तथा परमावश्यकता इन्द्रियाणां परमावश्यकता तथा भवति। अनन्तरं विभूतिपादस्य आरम्भः। विभूतिपादस्य आरम्भे तो अंतरंग साधनानाम् आरम्भे चर्चा। देशबन्धश्चित्तस्य धारणा। चित्तस्य एकस्मिन् देशे एव बन्धः तस्य नाम धारणा अस्ति। तत्र प्रत्यय एकतानता ध्यानं। तस्मिन्नेव यस्मिन् न चित्तस्य बन्धः चित्तस्य धारणा कृता तत्र यदा प्रत्ययस्य एकतानता भवति प्रत्ययान्तरं न भवति। मध्ये द्वितीय वृत्ति उत्पन्ना भूत्वा प्रत्यय भिन्न प्रकारं न उत्पादयति तदा तस्य अवस्थायाः नाम ध्यानम्। यदा स्वरूप शून्यमेव भवति। स्वरूप शून्यमेव नाम कस्य स्वरूप शून्यता इति उक्ता अस्ति तर्हि चित्तस्य। केवलं यत्र वयं चित्तस्य बन्धनं कृतवन्तः तत्र एकतानता यत्र अस्ति ध्येय विषयस्य तस्यैव अर्थमात्रस्य निर्भासः भवति। तदा चित्तस्य स्वरूप विषये तस्मिन् समये चिन्तनं न भवति। तदा समाधिः अस्ति। एवं त्रयम् एकत्र संयमः। त्रयं यदा एकत्र भवति तदा तस्य नाम संयमः। तज्जयात् प्रज्ञालोकः। यदा संयमस्य जय भवति संयमस्य सिद्धि भवति तदा प्रज्ञायाः आलोकः भवति। अस्माकं बुद्धिः तीक्ष्णा भवति तदा प्रज्ञायाः आलोकः इति उक्तः अस्ति। प्रज्ञालोकः तज्जयात्।
तत तस्य भूमिषु विनियोगः कस्य प्रज्ञालोकस्य भूमिषु विनियोगः करणीयः अस्ति। चित्तस्य भिन्न भिन्न भूम्यः सन्ति। यदा वयं समाधि अवस्थायां गच्छामः तदा वितर्क समापत्ति वितर्क अपि सविचारा निर्विचारा तथा च विचार वितर्क तो सविकल्पा निर्विकल्पा विचारा अपि सविचारा निर्विचारा एतादृश यदा तस्य भूमयः भवन्ति तत्र तस्य विनियोगः करणीयः अस्ति। विनियोगः नाम तत्र प्रज्ञायाः यः आलोकः अस्ति तेन तत्र यदा वयं तिष्ठामः तदा अस्माकम् अग्रे प्रगति तेन माध्यमेन भवति। आलोकेन अग्रिमा भूमि अस्माकं तथा स्पष्टा भवति। तस्य भूमिषु विनियोगः। एतत् त्रयं तु पूर्वेभ्यः अन्तरङ्गम् अस्ति। पूर्वं पञ्च अंगानि यानि उक्तानि सन्ति तानि तु बहिरंगानि सन्ति, एतानि तु अन्तरंगानि सन्ति। अन्तरंगं पूर्वेभ्यः इति उक्तम्। परन्तु तदपि बहिरंगं निर्वीजस्य निर्वीज समाधे तु एतत् त्रयमपि बहिरंगमेव अस्ति। तस्य सिद्धि तु इतोपि अग्रिमे सूच्यते। अत्र कश्चित् अपरा विषयः इदानीं किञ्चित् अग्रे चलामः। एवं महाभूतानां त्रिविध परिणामः भवति। परिणमनं भवति त्रिविधं नाम परिवर्तनं तत्र भवति। कथमस्ति यथा अत्र सुवर्णपिण्ड अस्ति। वामपक्षे लघु मंजूषायां सुवर्णखण्डाः सन्ति। तदा सुवर्णखण्डः ततः सुवर्णशलाका अनन्तरं कुण्डले द्वे दर्शिते नाम कुण्डलं। तदा सुवर्णखण्डः सुवर्णशलाका अनन्तरं कुण्डलम्। एवं त्रिविध यदा रूपेण भवति तदा पूर्वं तु सुवर्णे पिण्डधर्मः यदा पिण्डरूपेण अस्ति तर्हि पिण्डधर्मः। यदा शलाकारूपेण अस्ति तर्हि शलाकाधर्मः। यदा कुण्डलरूपेण अस्ति तदा कुण्डलधर्मः। एवं धर्मः उक्तः। एषः तु धर्मपरिणामः। तस्य भिन्न भिन्न रूपेण परिवर्तनं परिणमनम् इति दृश्यते सर्वेषु पदार्थेषु। एवं पूर्वधर्मनिवृत्तौ धर्मान्तरापत्ति इति धर्मपरिणामः। यदा शलाकारूपेण अस्ति तर्हि एतस्य पिण्डधर्मः निवृत्तः शलाकाधर्मः तत्र आगतः। यदा कुण्डलरूपेण अस्ति तदा शलाकाधर्मः निवृत्तः कुण्डलरूपेण कुण्डलधर्मः आगतः। तथैव एतस्य लक्षणपरिणामः अपि उक्तः अस्ति। लक्षणपरिणामः अस्ति यस्मिन् समये शलाकारूपेण अस्ति तदा शलाकारूपेण शलाकाधर्मः एतस्य अस्ति। तदा किं कुण्डलं नास्ति वा कुण्डलत्वं नास्ति कुण्डलं भवितुं न शक्नोति शक्नोति परन्तु वदति तस्मिन् समये कुण्डलधर्मः तु अनागतलक्षणः अस्ति। तस्य लक्षणं न आगतम् अस्ति। कुण्डलधर्मणः कुण्डलधर्मस्य लक्षणं न आगतम् अस्ति परन्तु एतत् कुण्डलं भवितुं शक्नोति एव। तथैव यदा कुण्डल धर्मः उदितः तदा ततः पूर्वं शलाकारूपेण आसीत् परन्तु शलाका तु पूर्वधर्मः विगतधर्मः।
एवं लक्षणम् अस्ति एतत्। अनन्तरम् अवस्था परिणामः उक्तः अस्ति। यदा कुण्डल निर्माणं कश्चित् करोति तदा सुवर्णखण्डस्य पूर्वं शलाकारूपेण सह एवं तनूकरणं करोति। कश्चित् पृच्छेत् इदानीं कुण्डलं तु न निर्मितं, परन्तु इदानीं तु शलाका निर्मिता एतस्य, तदा सः सुवर्णकारः सूचयति कुण्डल निर्माणं भविष्यति, क्रमशः भविष्यति। तो सः तस्य क्रमशः शनैः शनैः परिवर्तनं करोति, तदा कुण्डलरूपेण परिवर्तनं भवति। एवं तदा एतस्य अवस्था परिणामः, तत्र क्षणशः परिवर्तनम् अस्ति। एवं प्रत्येकं महाभूतस्य तु परिणमनं भवति। तत्र धर्मपरिणामः, लक्षणपरिणामः, अवस्थापरिणामः। चित्तस्य अपि त्रिविधा परिणामः उक्तः। चित्तस्य परिणमनं भवति। प्रथमा तु अस्ति निरोध परिणामः। यदा व्युत्थान संस्काराणाम् अभिभवः भवति, व्युत्थान संस्काराः निम्नतां गच्छन्ति, निरोध संस्काराः उदिताः भवन्ति, तदा एषः तु चित्तस्य निरोध परिणामः अस्ति। सामान्य स्थितौ तु व्युत्थान संस्काराः सन्ति अस्माकं चित्ते, ते व्युत्थान संस्काराः यदा निरोधकारणतः अभिभूता भवन्ति, तथा च निरोध संस्काराणाम् उदयः भवति, तदा एषः चित्तस्य परिणामः अस्ति निरोध परिणामः। तत्र निरोध परिणाम विषये सूत्रकारः वदति, व्युत्थान निरोध संस्कारयोः अभिभव प्रादुर्भावौ निरोध क्षण चित्तान्वयो निरोध परिणामः। निरोध क्षण चित्तस्य अन्वयः एषः अस्ति। कथमस्ति? व्युत्थान संस्काराणाम् अभिभवः भवति, निरोध संस्काराणां प्रादुर्भावः भवति, एषः चित्तस्य निरोध परिणामः उक्तः अस्ति। द्वितीय तो समाधि परिणाम। यदा निरुद्धावस्था भवति तदा तत्र सर्वार्थता भवति। नाम बाह्यवृत्तयः तु न सन्ति, परन्तु तत्र सर्वे विषयाः आगच्छन्ति, सर्वार्थतायाः तत्र प्रकटीकरणं भवति। यदा सर्वार्थतायाः अपि अभिभवः भवति, तथा च एकाग्रतायाः उदयः भवति, तदा एषः समाधि परिणामः अस्ति। क्रमशः एकाग्रता आयाति, सर्वार्थता अधोऽधः गच्छति। सर्वार्थानां सर्वेषु विषयेषु चित्तस्य सामर्थ्यम् अस्ति, परन्तु इदानीम् एकाग्रतायाः दिशि आरम्भः जातः। एषः तु चित्तस्य समाधिपरिणामः। एषः समाधिपरिणामः कदा भवति चित्तस्य? यदा निरोध परिणामः पूर्वं जाता, बाह्य व्युत्थान संस्कारेभ्यः निरुद्ध स्थिति आगता, तदा निरोध परिणामः जाता। निरोध परिणामः तु अस्ति तस्य प्रशांत बाहिता भवति। निरोध संस्कारा एव अस्माकं चित्ते तो चेतसि निरंतर रूपेण उदिताः जायमाना भवन्ति। तदा तु
एषा सर्वार्थता पुनः एकाग्रता एषा समाधि परिणामः। अनन्तरं यदा समाधि परिणामतः अग्रिमा स्थितिः नाम सर्वार्थतायाः अविभवा जाता एकाग्रतायाः उदय जायमाना अस्ति, तदा समाधि कारणतः एकाग्रताया उदय अस्ति, तदा तु तुल्य प्रत्ययोः स्थितिः अस्ति, तदा शान्ता भवन्ति उदिता भवन्ति। एते प्रत्यया तुल्यः प्रत्यया एतेषां शान्तता भवति, पुनः उदिता भवति, पुनः शान्तता भवति, पुनः उदिता भवन्ति। तदा तु चित्तस्य एकाग्रता परिणामः। चित्तस्य त्रिविध परिणामः उक्ताः सन्ति। तत्र निरोध परिणामः, समाधि परिणामः, एकाग्रता परिणामः च चित्तस्य उक्ताः सन्ति। तथैव भूतानाम् इंद्रियाणां तादृश धर्म परिणामः, लक्षण परिणामः, अवस्था परिणामः उक्ताः सन्ति। सूत्ररूपेण एतत् सर्वम् उक्तम्। शांत उदित व्यापदेश्य धर्मानुपाति धर्मी। यदा धर्माः शान्ताः सन्ति, उदिताः सन्ति, अव्यपदेश्याः सन्ति। शान्ता नाम येषां तो ये धर्मः पूर्वम् आसन् ते शान्ता जाता पूर्ववर्ती। अनन्तरं वर्तमान समय तो उदिताः ये धर्माः सन्ति। यथा सुवर्णशलाकायां तत्र शलाका धर्मः उदितः अस्ति, तस्य पिंड धर्मः तु शान्तः अस्ति। कुंडल धर्म अव्यपदेश्य धर्म अस्ति, इदानीं न प्रकटिता, तस्य प्रकटीकरणं न जातं। तादृशः एतेषु धर्म एतेषां यः आधारः अस्ति स तु धर्मी अस्ति, तस्मिन्नेव एतेषां परिणमनं भवति। तदवति परिणामत्रय संयमाद् अतीतानागत ज्ञानम। यदा त्रिषु अपि परिणामेषु संयमः भवति, धारणा ध्यान समाधि भवति, तदा अतीत अनागत ज्ञानम भवति। अतीतस्य ज्ञानं भवति यदा शान्तधर्मणः शान्तधर्मस्य विषये संयमः भवति, वर्तमान उदित धर्म विषये संयमः भवति, तथा च अव्यपदेश्य धर्म विषये त्रयाणां विषये यदा संयमः भवति, तदा अतीतस्य अनागतस्य च ज्ञानं भवति। महाभूतानां विषये अपि सा एव स्थितिः अस्ति, इन्द्रियाणां विषये अपि सा एव स्थितिः अस्ति, अस्माकं चित्तस्य विषये अपि सा एव स्थितिः अस्ति। यदा वयं संयमं कुर्मः तदा अतीत अनागत ज्ञानं भवति। अनन्तरम् इतः अन्यविध विभूतीनाम विवरणम् अस्ति, विभूतीनाम उल्लेखः अस्ति। विभूतीनाम विस्तरेण उल्लेखः विभूतिपादे अस्ति। सः विषयः तो कस्यचित् अनुभव गम्य विषय, यदि कश्चित् अनुभूतवान् अस्ति तदा सः किमपि वक्तुं शक्नोति। अस्माकं स्थितिः तु शब्दमात्रस्य स्थितिः अस्ति। तो तथापि एकवारं सामान्येन किम् उक्तं तस्य अवलोकनं वयं कुर्मः। शब्द अर्थ प्रत्ययानाम् इतरेतराध्यासात् संकरः तत्प्रविभाग संयमात् सर्वभूत ऋत ज्ञानम्। यदा काचित् भाषा अस्ति, वयं किमपि वदामः, तदा तत्र शब्दः कश्चित् अस्ति, तस्य अर्थः अस्ति, अनन्तरं तस्य प्रत्ययः अस्ति। यथा गो शब्दः अस्ति, शब्दः अस्ति, गकार अस्ति, ओकार अस्ति, एवं गो शब्दः अस्ति। शब्दः श्रूयते, तस्य कश्चित् अर्थः अस्ति। अर्थः अस्ति तत्र पुच्छम् अस्ति, चत्वारः पादाः सन्ति, शासना अस्ति, ककुद अस्ति, अनन्तरं शृङ्गद्वयम् अस्ति। तादृश तस्य शब्दस्य अर्थः
ततः अस्माकं चित्ते एकः प्रत्ययः भवति, तस्य एकं ज्ञानं भवति, हा गो अस्ति। यदा स प्रत्ययः भवति तदा गो शब्द श्रवण मात्रेण एव अस्माकं चित्ते प्रत्ययः पुनः उदितः भवति। यदि प्रत्यक्षतः न दृश्येत अपि तदापि गो एवं भवति। एवं भाषा तु तत्र शब्द अर्थ प्रत्ययः संकीर्णः अस्ति। स तु इतरेतर ध्यास संकरः भवति। परस्परम् एतेषां सम्बन्धः अस्ति। तो एतेषां सम्बन्धः तु मिश्रितः अस्ति। यदा तत्र विभागपूर्वकं संयमं कुर्मः, शब्दः का अस्ति, तस्य अर्थः का अस्ति, तस्य प्रत्ययः किम् अस्ति, तस्य बुद्धौ किं ज्ञानं स्पष्टं भवति, तदा सर्वभूतरुत ज्ञानं, सर्वभूतानां शब्दानां ज्ञानं भवति। ते किं वदन्ति इति ज्ञानं भवति। एतत् ज्ञानं कथं भवति इति तु योगिनः एव वक्तुं शक्नुवन्ति। परन्तु सामान्येन ये पशुपालकाः सन्ति ते पशूनां शब्दं किमपि श्रुत्वा हा इदानीम् एतस्य पिपासा स्यात्, बुभुक्षा स्यात्, कष्टं स्यात् इत्यादिकं तु तेषां तावत् ज्ञानं सामान्य जनानां भवति। अनन्तरं संस्कार साक्षात्करणा पूर्वजाति ज्ञानम्। यदा एतादृशानां संस्काराणां साक्षात्कारं कुर्मः तदा पूर्वजन्मनः ज्ञानं भवति, पूर्वजाति ज्ञानं भवति। एवम् उक्तम्। प्रत्ययस्य परचित्त ज्ञानं। यदा प्रत्ययस्य विषये वयं संयमं कुर्मः, नाम योगी संयमं करोति। प्रत्ययः तो शब्द अर्थ प्रत्यय, तस्य चित्ते कीदृशः प्रत्ययः अस्ति अन्यस्य, तद्यदि संयमं करोति योगी तर्हि परचित्तस्य ज्ञानं भवति। तत्र वदति न च तत्सालम्बनं तस्य विषयीभूतत्वात्। परचित्ते कीदृशः प्रत्ययः भवति, सः किं चिन्तयति, तस्य चित्ते कीदृशं ज्ञानम् उत्पन्नम् अस्ति, तत् विषयकं तु ज्ञानं भवति। परन्तु तस्य चित्तस्य इदानीं का स्थितिः अस्ति, तस्य निरुद्धावस्था वा, समाधि अवस्था वा, एकाग्रावस्था वा, व्युत्थानावस्था वा, तत् न शक्यते। कस्मात् न च तत्सालम्बनं, तस्य आलम्बनं नास्ति तत्र, तस्य विषयीभूतत्वात्। एवं अन्यपि अंतर्धान विषय कश्चित् उक्तः अस्ति। तदा काय रूप संयमात्। यदा कायस्य रूप विषये वयं संयमं कुर्मः तत् ग्राह्य शक्ति स्तंभे। यदा योगी स्वस्य कायस्य विषये रूप विषये संयमं करोति तदा तस्य ग्राह्य शक्ति, कायस्य या ग्राह्य शक्ति अस्ति तस्य स्तंभनं करोति। तदा चक्षुषः प्रकाशः यः अस्ति, अपरस्य चक्षुषः प्रकाशः, चक्षुप्रकाशः तस्य असंप्रयोगः भवति, तस्य सम्बन्धः ग्राह्य शक्त्या सह न भवति, तदा अंतर्धानं भवति। भाष्यकारः वदति एषः विषयः तु अन्येषु अपि अस्ति। यथा अत्र रूप विषय उक्तमस्ति, रसः, शब्दः, स्पर्शः इत्यादिकम् एतेषु एषः विषयः अस्ति। सोपक्रमं निरुपक्रमं च कर्म तत्संयमात् अपरान्त ज्ञानम् अरिष्टेभ्यो वा। अपरान्त ज्ञानं मृत्योः ज्ञानं भवति। कथं भवति? कर्म द्विविधम् अस्ति, सोपक्रमं निरुपक्रमं। यस्य आरम्भः जाता अस्ति स तु सोपक्रम कर्म अस्ति। यस्य आरम्भः इदानीं पर्यन्तं न जाता, यस्य फलानाम् इदानीम् आरम्भः न जाता अस्ति, निरुपक्रमं कर्म। एतयोः संयमात् तो अपरान्त ज्ञानं भवति। पर्यन्तं जीवनम् अस्ति, नाम एतानि कर्माणि यानि आरब्धानि सन्ति, तो तेषां फल समाप्ति कदा पर्यन्तं भविष्यति, कदा पर्यन्तं ते फलं नाम
फलीभूता सन्ति तो तावत् पर्यन्तं जीवनम् अस्ति इति अपरान्त ज्ञानं भवति। अथवा अरिष्टेभ्यः अरिष्टानि उक्तानि सन्ति तत्र गरुडपुराणे अग्निपुराणे वैदिकशास्त्रेषु अन्यत्र भिन्न भिन्न स्थानेषु एतादृशं लक्षणं भवति तर्हि एतादृशी स्थितिः भवति अरिष्टेभ्यः वा। अनन्तरम् उक्तं मैत्र्यादिषु बलानि यदा मैत्र्यादिषु संयमं कुर्मः तर्हि तादृशानि बलानि भवन्ति। मैत्र्यादिषु नाम भाष्यकारः तद् विषये वदति मैत्री करुणा मुदिता उपेक्षा इत्यादिकं। यदा मैत्री भावनायां संयमं कुर्मः तदा मैत्री बलं वर्धते, लोकः अस्माकं मित्रं भवति, मित्राणां संख्या वर्धते इत्यादिकं। तथा एव करुणा यदा करुणा विषये वयं संयमं कुर्मः तर्हि करुणाबलं वर्धते, तेन सर्वे अपि जनाः तत्र करुणया आप्लाविता भवन्ति। यथा योगी चिन्तयति तथा ते अपि चिन्तयन्ति करुणावतारा भगवान् बुद्धः यथा। मुदिता यदा प्रसन्नता भवति तत्रैव संयमं करोति योगी, तदा तं परितः सम्पूर्णस्य वातावरणस्य अपि प्रसन्नता भवति, ते अपि प्रसन्नाः तिष्ठन्ति। तथा एवं बलानि बलेषु यदि संयमं कुर्मः तदा हस्तिबलादीनि एवं हस्तिबलादीनि हस्तिस्तदृश बलं भवति भवति न भवति योगिनः वक्तुं शक्नुवन्ति। प्रवृत्त्यालोकन्यासात् सूक्ष्म व्यवहित विप्रकृष्ट ज्ञानम् प्रवृत्ति या अस्ति अग्रे तस्य वर्णनम् अस्ति। तस्य आलोकस्य यदा न्यासं कुर्मः यस्मिन् विषये न्यासं कुर्मः तेन सूक्ष्म व्यवहित विप्रकृष्ट ज्ञानं भवति। सूक्ष्म अतीव सूक्ष्मं यत् अस्ति सूक्ष्म वस्तूनाम् अपि सूक्ष्म विषयस्य अपि ज्ञानं भवति। तेन व्यवहित यदि मध्ये व्यवधानम् आगतं विते अपरस्मिन् पार्श्वे तादृशं व्यवधानम् आगतं तादृशस्य ज्ञानं भवति। दूरं यत् अस्ति तस्यापि ज्ञानं भवति। कथं प्रवृत्त्यालोकन्यासात् प्रवृत्ति अस्ति तो विशोका वा ज्योतिष्मति प्रवृत्ति। यदा विशोका ज्योतिष्मति प्रवृत्ति उत्पन्ना भवति तर्हि तत्र आलोकः तस्य आलोकस्य न्यासेन एतादृशं ज्ञानं भवति। अनन्तरं भुवनज्ञानं सूर्ये संयमात् यदा सूर्ये संयमं कुर्मः तदा भुवनज्ञानं भवति। कस्मात् सूर्य आत्मा जगतस्तस्तुषश्च अस्माकं लोकस्य यत्र वयं तिष्ठामः तस्य आत्मा तु सूर्यः अस्ति। तस्मात् यदा सूर्ये संयमं कुर्मः तदा भुवनज्ञानं भवति। सूर्य संयमं कुर्मः नाम सूर्यपिण्डे संयमं कुर्मः तस्य अर्थः शेषः अस्ति सूर्यस्य विषयकं यदि संयमं कुर्मः तदा तद्विषयकम् एव अस्माकं ज्ञानम् उदितं भवति, तद्विषयकम् एव अस्माकम् अध्ययनं भवति, तद्विषयकी एव बुद्धिः जागृता भवति, तथा भुवनज्ञानं भवति। चंद्रे ताराव्यूह ज्ञानं यदा वयं चंद्रे संयमं कुर्मः तदा ताराव्यूहानां ज्ञानं भवति। अस्माकं ज्योतिषशास्त्रम् अस्ति तस्य केन्द्रे तु चन्द्रमा अस्ति, तो तस्य आधारेण एव अस्माकं गणना इत्यादिकम् एतत् सर्वं भवति। तस्मात् तस्य तत्र संयमेन ताराव्यूह ज्ञानं। ध्रुवे तद्गति ज्ञानं यदा ध्रुवे संयमं कुर्मः तदा तद्गति ज्ञानम्। अस्माकं दृष्टौ तु ध्रुवः स्थिरः अस्ति परन्तु वस्तुतः तु तत्रापि काचित् गति अस्ति। ध्रुवः अपि सम्पूर्णं तस्य परिवारमण्डलं स्वीकृत्य आकाशगङ्गायाः परिभ्रमणं करोति इति वैज्ञानिकाः वदन्ति। एवं नाभिचक्रे कायव्यूह ज्ञानं यदा नाभिचक्रे संयमं कुर्मः तर्हि कायस्य विषये ज्ञानं भवति। अस्माकं शरीरस्य सञ्चालनं कथं भवति तेन कायव्यूह ज्ञानं भवति। एकं तत्र चिकित्साशास्त्रमपि किमपि न्यूरोथेरपी इति सैन्स् अस्ति विशिष्टः
तो तेषां कथनमस्ति यत् अस्माकं सम्पूर्ण शरीरस्य नाडीजालस्य केन्द्रं तु नाभिचक्रमस्ति। तत एव रोगानां तत्र उपचारः भवितुं शक्नोति इति ते तथा कुर्वन्ति। अन्यदपि मातुः उदरे यदा शिशुः भवति तर्हि नाभि केन्द्रेण एव सः सम्पूर्णं पोषणं प्राप्नोति। तो नाभिचक्रे यदा संयमं कुर्मः तर्हि कायव्यूहस्य ज्ञानं भवति। कंठकूपे क्षुत्पिपासा निवृत्तिः। यदा कंठकूपे संयमं कुर्मः तदा क्षुधायाः पिपासायाः च निवृत्तिः भवति, क्षुत्पिपासेन भवतः। एवं केचन जनाः सन्ति तेषां कृते भोजनं न आवश्यकं, मोक्षा पिपासा तेषां न भवति। मम कञ्चित् मित्रमस्ति, तस्य माता अपि तादृशी अस्ति, परन्तु सा योगिनी नास्ति। कदापि सा तथा संयम नाम तत्र ध्यान धारणा समाधि इत्यादिकं न आचरितवती, परन्तु अकस्मात् तस्य तथा स्थिति आगता। एकवारं कदाचित् सा संग्रहणी रोगेण पीडिता, बहु उपचारं कारितवन्तः। अनन्तरं कश्चित् आयुर्वेद चिकित्सकः आसीत्, तस्मात् तो औषधं स्वीकृतवन्तः। सः यथा तस्य विश्लेषणम् आसीत्, तस्य स्वमति अनुसारम् औषधं दत्तवान्। तेन एतस्य मातुः तु संग्रहणी रोगः गता, बुभुक्षा अपि गता। बहु परीक्षणम् इत्यादिकं कारितवन्तः, परन्तु 2-3 मासानन्तरं चिकित्सकाः उक्तवन्तः एतस्य इदानीं कश्चित् रोगः नास्ति, एषा स्वस्था एव अस्ति। तदारभ्य सा तत्र किमपि भोजनं न करोति। एवं केषाञ्चित् तथा भवति, किं कारणं स्यात् न जानीमः वयं। कंठकूपे क्षुत्पिपासा निवृत्तिः भवति यदा कंठकूपे संयमं कुर्मः। एवं कूर्मनाड्यां स्थैर्यं, कूर्मनाडी भवति तत्र संयमेन स्थैर्यं भवति। मूर्धज्योतिषी सिद्ध दर्शनं सर्शनम् उल्लिखितं, दर्शनम् अस्ति, दर्शनं सर्शनं न। मूर्धज्योतिषी सिद्ध दर्शनं, यदा मूर्धज्योतिषी संयमं कुर्मः तदा सिद्ध दर्शनं भवति, सिद्धानां दर्शनं भवति। अनन्तरं वदति प्रातिभाद्वा सर्वं, यदि प्रातिभ ज्ञानं भवति तदा सर्वं भवति। यत्किमपि इदानीं पर्यन्तम् उक्तमस्ति तत् सर्वं भवति प्रातिभ ज्ञानेन, यदा प्रातिभ ज्ञानस्य उदयः भवति। एवं तो प्रातिभ ज्ञानेन सर्वं भवति। प्रातिभ ज्ञानं कदा भवति? तत्र वदति सत्त्वपुरुषयोः अत्यन्त संकीर्णयोः प्रत्याय विशेषो भोगापरार्थात् स्वार्थ संयमात् पुरुष ज्ञानम्। यथा सत्त्वम् अस्ति तथा च पुरुषः अस्ति, नाम संसारः यः अस्ति तथा च पुरुषः अस्ति, एतयोः तु असंकीर्णता अस्ति स्वभावतः। परन्तु यदा वयं लोके भवामः तदा एतयोः संयोगम् एव अनुभवामः, संयोगकारणतः बन्धनम् अस्ति। यदा एतयोः तत्र पृथक् पृथक् भावः अस्ति, सत्त्वं भिन्नम् अस्ति, पुरुषः भिन्नः अस्ति, तदा एतयोः पृथक्तायाः यदा स्पष्टता भवति तदा प्रत्यय विशेषः भवति, विशेष ज्ञानं भवति। तदा वदति प्रातिभ ज्ञानं भवति। प्रातिभ ज्ञानं नाम तथा प्रातिभ श्रवण वेदना आदर्श स्वाद वार्ता जायन्ते, तेन दिव्य श्रवणं भवति, दिव्य स्पर्शः तस्य अनुभवः भवति, आदर्शः दिव्य वयं दर्शनं प्राप्तुं शक्नुमः, दिव्य रसानाम् अनुभवं कर्तुं शक्नुमः, दिव्य गन्धस्य घ्राणं कर्तुं शक्नुमः। एवं तत्सर्वं प्रातिभ ज्ञानम् अस्ति। वदति
प्रातिभज्ञानात् सर्वं भवितुं शक्नोति यत्किमपि पूर्वमुक्तमस्ति प्रातिज्ञानोत्पत्त्या सर्वम् उक्तम् अनन्तरं योगदर्शनकाराः अस्मान् सावधानान् करोति ये समाधौ उपसर्गा सिद्धयः एवं ते समाधौ उपसर्गाः सिद्धयाः एतः सिद्धया तु समाधि निमित्तम विघ्न रूपेण एव सन्ति विघ्नाः सन्ति उपसर्गाः सन्ति यदा समाधिषु एव योगिनः मनः भवति तत्र एव योगी लग्नः भवति तदा एतस्य कृते तु तत्र प्रगति अवरुद्धा भवति तस्मात् तस्य समाधि भावना न भवति तस्मात् भगवान सूत्रकाराः द्विवारम् अस्मान् सावधानान् करोति एकवारं तो विभूतिपादे वदति अपरं कैवल्यपादे पुनः स वदति एवं सावधानं करोति एवं सावधानं करोति अग्रे अपि भिन्न भिन्न सिद्धयः उक्ताः सन्ति अद्य तु यथा निर्दिष्टः अस्मि डॉक्टर संजीव महोदयेन तथा पादोन पंचवादनं जातम् हरि ओम